धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्समः मामकाः पाण्डवाश्चैव किमकुर्वत सञ्जय। सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदा आचार्यमुखसन्दम्य राजा वचनमब्रवीत् पश्यैतान् पाण्डवपुत्राणाम् आचार्य महतीं च व्यूढान् द्रुपदपुत्रेण तव शिष्येन धीमता अत्र शूरा महेश्वासा भीमार्जुनसमायुधि युयुधानो विराटश्च द्रुपदश्च महारथः धृष्टकेतुश्चेकितान् काशीराजश्च वीर्यवान् पुरुजित् कुन्तिभोजश्च शैब्यश्च नरपूर्णमा युधामन्युश्च विक्रान्त उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथा अस्माकं तु विशिष्टाय तान्निबोधद्विजोत्तमो नायका मम सैन्यस्य सौभ्यार्थं तान् ब्रवीमि ते भवान् भीष्मश्च कर्णश्च नृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च अन्ये च बहवः शूरा मदर्थे त्यक्तजीविता नानाशस्त्रप्रहरणा सर्वे युद्धविशारदा अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्विदेमेषा बलं भीष्माभिरक्षितम् अयनेषु च सर्वेषु यथा भागनमस्थिताः।